अस्या विद्या द्वितय सचिवस्य प्रभवतो विवर्तायस्यैते वियदनिलतेजो भवनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतम्। एतावत्पर्यन्तं समन्वयाधिकरणस्य द्वितीयवर्णके ब्रह्मात्मैकत्वविज्ञानं संपदादिरूपं न इति भामतीकारैः निरूपितं। तत्प्रसंगे संपदुपासनस्य प्रतीकोपासनस्य इति केषाञ्चित् उपासनानां स्वरूपपरिचयः अपि अस्माभिः प्राप्तः। अनन्तरं शास्त्रम् इदन्तया ब्रह्म न प्रतिपिपादयिष्यति, किन्तु अविद्याप्रयुक्तं यत् संसारित्वं वर्तते तन्निवर्तयति इत्यवगतम्। तस्मिन्नेव प्रसंगे तत्त्वमसि वाक्यार्थः अस्माभिः श्लोकमाध्यमेन अवगतः। तत्त्वं पदाभ्यां विशुद्धचिदात्मा एव जहदजहल्लक्षणया बोध्यते, तदा सकलान् कर्तृत्वादीन् पदार्थमलान् निजान् त्यजति इति एतावत्पर्यन्तम् अस्माभिः गते पाठे दृष्टमासीत्। अद्यतनः विचारः अत्यन्तं सरलः वर्तते, प्रायः सर्वेषां सुपरिचितः वर्तते। कैश्चित् दार्शनिकैः मोक्षस्य उत्पाद्यत्वम् उक्तम् अस्ति। तन्निराकरणार्थम् अयमेकः अवसरः वर्तते। परपक्षे मोक्षस्य अनित्यत्वं प्रतिपादनीयम् इति अद्यतनः विचारः। तत्र प्राधान्येन अस्माभिः किं चिन्त्यते इत्युक्ते, मोक्षस्य चतुर्विधं कर्मत्वं नास्ति, निर्वर्त्यः मोक्षः इत्यपि स्वीकर्तुं न शक्यते, प्राप्यः संस्कार्यः उत्पाद्यश्च मोक्षः इत्यपि अस्माभिः स्वीकर्तुं न शक्यते इत्येतत् प्रतिपादनीयमस्ति। तत्र तत्र वेदान्तग्रन्थेषु अयं विचारः आगतः एव वर्तते। अतः प्रायः अनायासेन वयम् अवगन्तुं शक्नुमः इति भावयामि। पश्यन्तु, पुटसङ्ख्या 25,100 125th पेज नंबर अस्माकं PDF मध्ये। तत्रापि अन्तिमा पंक्तिः परपक्षे मोक्षस्य अनित्यताम् आपादयति यस्य त्विति इति आरभ्यते। मूले भाष्यकारैः किं लिखितमस्ति? यस्य तु उत्पाद्यः मोक्षः तस्य मानसं वाचिकं कायिकं वा कार्यम् अपेक्षते इति युक्तम्। अयं पूर्वपक्षो वर्तते। केषाञ्चित् मते मानसं कर्म अनुष्ठीयते चेत् किञ्चिदपूर्वं जायते, ततश्च मोक्षः जायते, अथवा वाचिकं कर्म जपादिकं किञ्चित् क्रियते, कायिकं कर्म यदि अनुष्ठीयते तर्हि तज्जन्यं किञ्चित् कार्यम् अपूर्वं कालान्तरे मोक्षं जनयिष्यति, तर्हि तेषां मते उत्पाद्यः मोक्षः वर्तते इति स्थितिः। तर्हि तत्र परपक्षे मोक्षस्य अनित्यताम् आपादयति यस्य तु उत्पाद्यः मोक्षः इत्यादिना। इतः परं भामत्यनुसारेण एव पठामः। अत्यन्तं सरलः विचारः। इतः परं यां पंक्तिं पठामि तत्र आदौ पंक्तिशोधनं क्रियतां। प्रमादवशात् किञ्चित् अन्यथा मुद्रितं वर्तते। कार्यम् अपूर्वं वागादि व्यापारजन्यम् इति अपेक्षितम्। तत्र यागादि व्यापारजन्यम् इति मुद्रितम् अस्ति, किन्तु यस्याः पंक्तेः व्याख्यानम् अस्माभिः क्रियमाणमस्ति तत्र यागः न प्रविष्टः वर्तते। कायिकं वाचिकं मानसिकम् इति अस्ति।
तर्हि वाचिकं कर्म तज्जन्यं किञ्चिदपूर्वम् इति विवक्षितम् अस्ति। अतः कृपया परिष्कुर्वन्तु कार्यम् अपूर्वं वागादिव्यापारजन्यं। वाक् इति पदेन जपः लक्ष्यते। तर्हि जपः क्रियते चेत् किञ्चित् कार्यं किञ्चिदपूर्वं जायते। तम् अपेक्षते मोक्षः स्वोत्पत्तौ। वाचिकं यत् कर्म जपादिकं तज्जन्यं यत् कार्यम् अर्थात् अपूर्वं वर्तते तम् अपूर्वम् अपेक्षते मोक्षः स्वोत्पत्तौ। मोक्षः स्व उत्पत्त्यर्थं वागादिव्यापारजन्यम् अपूर्वम् अपेक्षते इति पंक्तेरर्थः। किन्तु अस्मिन् पक्षे कः क्लेशः इत्युक्ते अपूर्वजन्यः मोक्षः अङ्गीक्रियते चेत् तस्य सुतराम् अनित्यत्वं स्यात्। तदेव उक्तं भाष्यकारैः तयोः पक्षयोरिति। तयोः पक्षयोः मोक्षस्य ध्रुवम् अनित्यत्वं निश्चयेन अनित्यत्वम् आयाति। कयोः पक्षयोः इत्युक्ते किञ्चित् विस्तरेण तदीयं मतं निरूपयन्ति भामतीकाराः। यस्य मते निर्वर्त्यः मोक्षः यस्य च मते विकार्यः मोक्षः इति अनयोः पक्षयोः मोक्षस्य ध्रुवं निश्चयेन अनित्यत्वम् आयाति इति स्थितिः। इदानीं के तथा वदन्ति? निर्वर्त्यः मोक्षः इति कस्य मतं? विकार्यः मोक्षः इति कीदृशं मतम् इति किञ्चित् पश्यामः। बौद्धानाम् अवान्तरप्रक्रिया अस्माभिः ज्ञातव्या वर्तते। अत्र पश्यन्तु, बौद्धाः किं वदन्ति? क्षणिकं विज्ञानम् आत्मा, क्षणिकविज्ञानधारायाः आत्मत्वं वदन्ति। इदानीमपि क्षणिकविज्ञानधारा वर्तते। मोक्षकाले अपि क्षणिकविज्ञानधारा वर्तते। किन्तु किं वैलक्षण्यमस्ति इति किञ्चित् ज्ञातव्यम्। इदानीं बन्धावस्थायां संसारावस्थायां उपप्लुतविज्ञानधारा वर्तते। उपप्लुतविज्ञानधारा इत्यस्य कोऽर्थः? शोकदुःखाद्युपप्लुतविज्ञानधारा वर्तते। उपप्लवो नाम विघ्नः, उपसर्गः। विषयसम्बन्धेन शोकदुःखादिसम्बन्धः आगतः। तर्हि विज्ञानस्य शोकदुःखादिसम्बन्धः आगतः। एतद्यत् शोकदुःखादिकं वर्तते तदेव उपप्लवः, उपसर्गः, विघ्नः इत्युच्यते। तर्हि इदानीं संसारावस्थायां शोकदुःखाद्युपप्लुतविज्ञानधारा वर्तते। यावत्पर्यन्तम् एतादृशी धारा इत्युक्ते शोकदुःखाद्युपप्लुतविज्ञानधारा यावत्पर्यन्तं वर्तते तावत्पर्यन्तं बन्धः अनुवर्तते। मोक्षः प्राप्तव्यः चेत् किं क्रियताम् इत्युक्ते काश्चन भावनाः कर्तव्याः इति बौद्धाः वदन्ति। तेषाम् इदं पारिभाषिकं पदं, भावनाः कर्तव्याः। काः भावनाः? सर्वं क्षणिकं क्षणिकं, सर्वं दुःखं दुःखम् इति बहुवारं चिन्तनीयं। प्रायः चतस्रः भावनाः सन्ति। ताभिः भावनाभिः उपप्लवस्य निवृत्तिर्भवति। भावनाभिः उपप्लवे निवृत्ते सति विशुद्धविज्ञानोत्पादः मोक्षः निर्वर्त्यः इति ते वदन्ति। अशुद्धं ज्ञानं विषयाकारकम् इदानीमपि वर्तते। भावनया उपप्लवे निवृत्ते सति विशुद्धविज्ञानधारा, निर्विषयिणी विशुद्धविज्ञानधारा अवशिष्यते। स एव मोक्षः। तथा च सः मोक्षः निर्वर्त्यः, भावनया निर्वर्त्यः मोक्षः इति केचन बौद्धाः वदन्ति। अन्ये केचन मोक्षस्य विकार्यत्वं वदन्ति। विकार्यत्वम् इत्यस्य कोऽर्थः इत्युक्ते पूर्वं संसारित्वं वास्तवम् आसीत्, उपासनया तज्जन्य अपूर्वेण वा वास्तविकं संसारित्वम् अपगतं, नूतनं रूपम् आगतं, तदेव रूपं मोक्षः इत्युच्यते। इत्थं कैश्चित् वर्णनं क्रियते। तर्हि अस्मिन् मते
मोक्षस्य विकार्यत्वम् आयाति। पूर्वं यत् विद्यते स्म तस्य अपगमपूर्वकं नूतनरूपस्य आविष्कारः विकारः इत्युच्यते। उपयन् अपयन् धर्मः विकरोति हि धर्मिणम् इति न्यायः। कश्चित् धर्मः आगच्छति अथवा विद्यमानः गच्छति चेत् विकारो जातः इति व्यवहारः, तथा सति मोक्षस्य विकार्यत्वम् आयाति इति स्थितिः। एतत् पक्षद्वयं स्मरन्तु। एतदनुसारेण पङ्क्तिसमन्वयः अस्माभिः कर्तव्यः अस्ति। मोक्षस्य निर्वर्त्यत्वं कैश्चित् बौद्धैरुच्यते, केचन मोक्षस्य विकार्यत्वम् अपि वदन्ति। अनयोः पक्षयोः मोक्षस्य अनित्यत्वं निश्चयेन स्वीकर्तव्यम् आपतति। एतन् निरूपणार्थम् अग्रिमः भामतीग्रन्थः प्रवर्तते, पश्यामः। तयोः पक्षयोरिति निर्वर्त्य विकार्ययोः। इदानीं बौद्धानां काचित् प्रक्रिया, तत्र सन्दर्भं स्पष्टीकृतवान् अस्मि अहम्। इदानीं पङ्क्तितः स एव अर्थः अस्माभिः ज्ञातव्यः वर्तते। पश्यन्तु, क्षणिकं ज्ञानमात्मा इति बौद्धाः इदं प्रसिद्धं वचनं। तथा च विशुद्धविज्ञानोत्पादः मोक्षः इति निर्वर्त्यः मोक्षः इति। एतावती एव पङ्क्तिः। अतः तत्र सम्यक् ज्ञातव्यं, विशुद्धविज्ञान उत्पादः मोक्षः। तर्हि मोक्षः निर्वर्त्यो भवति। को भेदः? पूर्वम् अपि विज्ञानधारा आसीत्, इदानीमपि विज्ञानधारा अस्ति, किन्तु भेदः एतावानेव। पूर्वम् उपप्लुतविज्ञानधारा आसीत्, इदानीं विशुद्धविज्ञानधारा वर्तते इति भेदः स्मर्तव्यः अस्ति। अस्तु, निर्वर्त्यः मोक्षः इति मतं जातं बौद्धानाम्। इतः परं विकार्यः मोक्षः इति ये वदन्ति तेषां मते का स्थितिः? अन्येषां तु संसाररूप अवस्थाम् अपहाय या कैवल्यावस्थावाप्तिः आत्मनः सः मोक्षः। कः मोक्षः? पूर्वम् आत्मनः संसारावस्था आसीत्, इदानीं सा उपासनजन्य अपूर्वेण अपगता, नूतना अवस्था काचित् आत्मना प्राप्ता। का सा अवस्था? कैवल्यावस्था। पूर्व विद्यमान संसार रूप अवस्थाम् अपहाय या कैवल्य रूपा अवस्था आत्मना प्राप्यते, तादृश कैवल्यावस्था वाप्तिः एव आत्मनः मोक्षः इत्युच्यते। किन्तु इदं मतं स्वीक्रियते चेत् मोक्षस्य विकार्यत्वं सुतरामायाति इति स्थितिः। पुनः पङ्क्तिं पठामि, अत्यन्तं सरलः विषयः। अन्येषां तु संसाररूप अवस्थाम् अपहाय या कैवल्यावस्थावाप्तिः आत्मनः सः मोक्षः इति विकार्यो मोक्षः। तस्य एकम् उदाहरणं यच्छन्ति, अत्यन्तं सरलं प्रसिद्धं च उदाहरणं। यथा पयसः पूर्वावस्थापहानेन अवस्थान्तरप्राप्तिः विकारः दधि इति। क्षीरस्य दध्नश्च परस्परं भेदः अस्माभिः ज्ञातुं शक्यते। दधि पूर्वं क्षीररूपेण आसीत्, इदानीं दध्याकारेण वर्तते। किं जातं? पूर्व अवस्थायाः वारणं जातं, नूतनावस्थायाः प्राप्तिः जाता। तर्हि क्षीरस्य विकारो दधि इति व्यवह्रियते। तद्वत् आत्मनः संसारावस्था वास्तविकी आसीत्, सा केनचित् साधनेन अपसारिता, इदानीं कैवल्यरूपा नूतना अवस्था आत्मना प्राप्ता वर्तते। इदानीम् आत्मा मुक्तः इत्युच्यते। तर्हि अयं यः मोक्षः सः अवश्यं विकारो भवति, विकार्यः भवति मोक्षः इति स्थितिः। यथा पयसः पूर्वावस्थापहानेन अवस्थान्तरप्राप्तिः विकारो दधि इति जातं। तर्हि एतन्मतद्वयं स्मर्तव्यं, निर्वर्त्यः मोक्षः, विकार्यः मोक्षः। अनयोः पक्षयोः कः दोषः सिद्धान्तिना वेदान्तिना उच्यते? मोक्षस्य ध्रुवम् अनित्यत्वं स्यात्। कुतः? कार्यत्वेन हेतुना अनित्यत्वम् अनुमातुं शक्यते। अनुमानप्रयोगं दर्शयन्ति। पश्यन्तु, तदेतयोः पक्षयोः अनित्यता मोक्षस्य कार्यत्वात् दधिघटादिवत् इति। अनुमानप्रयोगः कथं कर्तव्यः? मोक्षः अनित्यः कार्यत्वात् दधिघटादिवत् इति।
तर्हि पक्षद्वयं जातं यत्र मोक्षस्य अनित्यत्वम् आयाति। इदानीं तृतीयः एकः प्रकारः प्रदर्श्यते। मोक्षस्य प्राप्यत्वं भवतु। मोक्षः प्राप्यते इति अस्तु, मोक्षः निर्वर्त्यते चेत् अनित्यत्वमस्ति, मोक्षः विकार्यते, विकार्यत्वं मोक्षस्य चेदपि अनित्यत्वम् आपद्यते। तर्हि प्राप्यत्वमस्तु मोक्षस्य, मोक्षः प्राप्यते इति उच्यतां। तदर्थं श्रुतिमेकां प्रमाणीकरोति। वस्तुतः श्रुतेः पारमार्थिकः अर्थः सः न, किन्तु यथाश्रुतार्थं स्वीकृत्य विचारम् अकृत्वा श्रुत्यर्थः वर्ण्यते चेत् किञ्चित् तदीयं मतम् उपपादयितुं शक्यते। तत् पश्यामः। किम् अस्ति इत्युक्ते एका श्रुतिः वर्तते, अथ यदतः परो दिवो ज्योतिर्दीप्यते इति। अतः परः दिवः ज्योतिः दीप्यते इति वर्तते। इत्युक्ते अहमादौ अभिप्रायं वदामि। अस्य नाम पूर्वपक्षी कीदृशम् अर्थम् अस्याः श्रुतेः वर्णयति, स्वकीयं मतं च उपस्थापयति इति ज्ञातव्यम्। अनन्तरं पङ्क्तिसमन्वयः कर्तव्यः। किं वर्तते इत्युक्ते अत्रापि ब्रह्म वर्तते, दिवः परः अन्यत्र दूरे कुत्रचित् अपि ब्रह्म वर्तते। किन्तु कः भेदः? उभयत्र ब्रह्म वर्तते। अत्र ब्रह्म वर्तते, दूरे दिवः परः अपि ब्रह्म वर्तते। अत्र यत् ब्रह्म तत् कीदृशं वर्तते इत्युक्ते विकार संबंधी वर्तते। किन्तु दूरे दिवः परः यत् ब्रह्म वर्तते तत् विकार असंबंधी ब्रह्म वर्तते। सम्यक् ज्ञातव्यम्। अत्रापि ब्रह्म वर्तते, तत्रापि ब्रह्म वर्तते। अत्र यत् ब्रह्म तद् विकार संबंधी, अन्यत्र दूरे यत् ब्रह्म तद् विकार असंबंधी। इदानीं जीवेन मोक्षः प्राप्तव्यः इत्युक्ते तत् विकार असंस्पृष्टं ब्रह्म प्राप्तव्यं वर्तते। तदर्थं किं कर्तव्यम् इत्युक्ते उपासना अनुष्ठेया। तज्जन्यं किञ्चित् अपूर्वं वर्तते। इदम् अपूर्वं तादृशं ब्रह्म प्रापयति, विकार असंस्पृष्टं ब्रह्म प्रापयति। यथा यजेत स्वर्गकामः इति वाक्यविहितं कर्म केनचित् अनुष्ठीयते चेत् तस्य आत्मनि अन्तःकरणे वा अपूर्वं किञ्चित् जायते, तच्च अपूर्वं तस्मै यजमानाय कालान्तरे स्वर्गरूपं फलं प्रददाति। तद्वत् अत्रापि उपासनाजन्यं किञ्चित् अपूर्वं वर्तते, तच्च अपूर्वं कालान्तरे किं करोति? तदेव कालान्तरे विकार असंबन्धिनं ब्रह्म प्रापयति इति अस्य वक्ष्यमाणस्य मतस्य सारल्येन संग्रहः मया कृतः। इतः परं तत्र पङ्क्तिशः अयमेव अर्थः ज्ञातव्यः अस्ति। पङ्क्तिं पठामि, अर्थं कथयितुं प्रयतिष्ये। पश्यन्तु। अथ यदतः परो दिवो ज्योतिर्दीप्यते इति श्रुतेः ब्रह्मणः विकृत अविकृत देशभेदावगमात्। पश्यन्तु, इयं श्रुतिः अस्ति। अस्याः श्रुतेः किम् अवगन्तुं शक्यते? ब्रह्मणः कश्चित् विभागः कर्तुं शक्यते। विकारेण अवच्छिन्नम् एकं ब्रह्म, विकारेण अनवच्छिन्नम् अपरं ब्रह्म इति कश्चित् विभागः कर्तुं शक्यते। औपाधिकः भेदः एव अयं, वास्तविकः भेदः न। यथा घटावच्छिन्नाकाशः अनवच्छिन्नाकाशः इति। घटावच्छिन्नाकाशः इति अस्माभिः ज्ञायते। अनवच्छिन्नाकाशः कुत्र अस्ति इत्युक्ते घटान्तर्गततया अनवच्छिन्नाकाशो न वर्तते, यतोहि सः घटावच्छिन्नः किल जातः वर्तते। अतः अनवच्छिन्नाकाशः अन्यत्र वर्तते, सः मया प्राप्तव्यः इति यथा अस्माभिः व्यवहर्तुं शक्यते, तद्वदेव विकाराणां यो देशः तत्सम्बन्धी ब्रह्म किञ्चित् वर्तते। यत्र विकाराः न सन्ति तादृशदेशे अपि किञ्चित् ब्रह्म वर्तते, विकार असंस्पृष्टं ब्रह्म, तद्मया प्राप्तव्यं वर्तते। तदर्थं विधिना यत् उपासनं विहितं वर्तते तन्मया अनुष्ठेयं यथाविधि। तज्जन्यं किञ्चित् अपूर्वं वर्तते, तदेव तादृशं ब्रह्म प्रापयति। तर्हि इयं या प्राप्तिः सा अपेक्षिता। प्राप्यत्वं मोक्षस्य भवतु इति आशयेन पूर्वपक्षी वदति। अथ यदतः परो दिवो ज्योतिर्दीप्यते इति श्रुतेः
ब्रह्मणः विकृत अविकृत देश भेद अवगमात् अविकृत देश ब्रह्म प्राप्तिः उपासनादि विधि कार्या भविष्यति। अविकृत देश अवच्छिन्नं यद् ब्रह्म तत्प्राप्तिः मोक्षः। स च मोक्षः कथम् इत्युक्ते उपासनादि विधि कार्या। उपासनाजन्यं यत् अपूर्वं तज्जन्या सा प्राप्तिः भविष्यति। तथा च प्राप्य कर्मता ब्रह्मणः मोक्षस्य ब्रह्मणः प्राप्यत्वम् आयाति किल। कथं प्राप्यत्वं नास्ति इति त्वया उक्तं। पश्यन्तु, अहं पूर्वम् एव उक्तवान्, चतुर्विधं कर्मत्वं शङ्क्यते, क्रमेण निराक्रियते। विकार्यत्वं वारितं, अन्यत् किं वारितं, निर्वर्त्यत्वं वारितं। कः दोषः उक्तः, घटादिवत् अनित्यत्वं स्यात् इति दोषः उक्तः। इदानीं पूर्वपक्षी कं प्रश्नं करोति, प्राप्यत्वं मोक्षस्य भवतु। किमर्थं, कथं प्राप्यत्वम् उपपादयितुं शक्यते इत्युक्ते अविकृतदेश संबंधि ब्रह्म प्राप्तिः उपासनाजन्य अपूर्वजन्या वर्तते। इत्थं सः स्वकीयं पक्षं निरूपयति। अतः मोक्षस्य ब्रह्मणो वा प्राप्यकर्मत्वम् अस्तु इति आशयः। पश्यन्तु, अथ यदतः परो दिवो ज्योतिर्दीप्यते इति श्रुतेः ब्रह्मणः विकृताविकृतदेश भेदावगमात् अविकृतदेश ब्रह्म प्राप्तिः उपासनादि विधि कार्या भविष्यति। तथा च प्राप्यकर्मता ब्रह्मणः इत्यत आह। न च आप्यत्वेनापि कार्यापेक्षा स्वात्मस्वरूपत्वे सति अनाप्यत्वात् अत्यन्तं सरलम् उत्तरं वर्तते। अन्यत् अन्येन प्राप्तुं शक्यते। जीव ब्रह्मणोः यदि भेदः स्यात् तर्हि जीवेन ब्रह्म प्राप्तुं शक्यते। अन्यत् अन्येन प्राप्तुं शक्यते, तदर्थं किञ्चित् अनुष्ठेयं वर्तते। किन्तु यत्र अत्यन्त ऐक्यं वर्तते तत्र किं केन प्राप्यताम्। अतः प्राप्यकर्मत्वं ब्रह्मणो नास्ति इति वदन्ति। किन्तु तत्र एकम् अत्यन्तम् आलङ्कारिक भाषया एकम् उदाहरणं दत्तमस्ति। उदाहरणं सरलं, तत्रत्यानां पदानां केषाञ्चित् अर्थः अस्माभिः ज्ञातव्यः वर्तते। तदर्थमेव यत्नो विधेयः अस्ति। पश्यन्तु, अन्यत् अन्येन विकृतदेशपरिहाण्या अविकृतदेशं प्राप्यते। पश्यन्तु, विकृतदेशस्य परिहननं कृत्वा, परित्यागं कृत्वा अविकृतदेशावच्छिन्नं ब्रह्म प्राप्तुं शक्यते यदि इदम् अन्यत् स्यात्। अन्यत् अन्येन प्राप्तुं शक्यते। विकृतदेशपरिहाण्या अविकृतदेशप्राप्तिः सम्भावयितुं शक्यते यदि द्वयोः अत्यन्तभेदः स्यात्। उदाहरणार्थम् एकम् उच्यते, तद्यथा। समीचीना पंक्तिरस्ति, अहं पठामि। कदाचित् ममापि पठनम् अत्यन्तं रोचकं न स्यात्, किन्तु पश्यामः। तद्यथा उपवेलं जलधिः अतिबहल चपल कल्लोल माला परस्पर आस्फालन समुल्लसत्थेन पुञ्जस्तबकतया विकृतः मध्ये तु प्रशान्त सकल कल्लोलोपसर्गः स्वस्थः स्थिरतया अविकृतः तस्य मध्यम अविकृतं पौतिकः पोतेन प्राप्नोति। पौतिकः पोतेन प्राप्नोति। पौतिकः इत्युक्ते पोतेन चरति यः। पोतः इत्युक्ते नौका, नौः। तया नौकया यः जले विहरणं करोति सः पौतिकः। पोतः इत्युक्ते नौका, पौतिकः पोतेन चरति इति पौतिकः। पौतिकः पोतेन प्राप्नोति। किं प्राप्नोति इत्युक्ते तत्र अस्माभिः इदं ज्ञातव्यमस्ति। आदौ विवक्षां वदामि, अनन्तरं पदार्थं पश्यामः। समुद्रः वर्तते किल, तत्र तटस्य समीपे यः समुद्रभागः सः अत्यन्तं चपलः वर्तते। यथा यथा वयं समुद्रस्य मध्यभागं प्रविशामः तथा तथा तत्र चापल्यं नास्ति, अत्यन्तं प्रशान्तः समुद्रः दृश्यते, स्थिरता वर्तते। किन्तु तटस्य समीपम् आगच्छामः चेत् अत्यन्तं चलनं वर्तते। तर्हि पौतिकः किं करोति, अस्मात् देशात् तं देशं
प्राप्नोति अन्यत् अन्येन प्राप्तुं शक्यते इति स्थितिः तदर्थम् इदम् उदाहरणं वर्तते इदानीं पदस्य अर्थं ज्ञातुं प्रयतामहे बहु आलङ्कारिक शैली अत्र उपयुक्ता अस्ति उपवेलं वेला इत्युक्ते तीरम् अथवा तटः तर्हि तटस्य समीपे तीरस्य समीपे वेलायाः समीपे उपवेलं जलधिः समुद्रः सः कीदृशः वर्तते जलधिः तीरस्य समीपे कथं वर्तते इत्युक्ते अतिबहल चपल कल्लोलमाला परस्पर आस्फालन समुल्लसत् फेन पुञ्जस्तबकतया विकृतः जलधिः विकृतः वर्तते तस्य विकारं प्रति किं कारणम् इत्युक्ते फेन पुञ्जस्तबकः कारणं फेनः ज्ञायते तस्य पुञ्जः नाम समूहः सः फेनः किमर्थम् आगतः आस्फालनेन घर्षणेन आगतः वर्तते केषां घर्षणं कल्लोलमालानां घर्षणं वेव्स् इति वदामः खलु तेषां परस्परं घर्षणं तत् किमर्थं जातम् इत्युक्ते सा कल्लोलमाला कीदृशी वर्तते इत्युक्ते अतिबहलम् इत्यनेन महत्त्वं विवक्षितम् अस्ति कल्लोलमाला अतिबहला इत्युक्ते महती वर्तते पुनश्च चपला वर्तते इत्युक्ते स्थिरा नास्ति चाञ्चल्यं वर्तते इत्याशयः इदानीं प्रायः पदानाम् अर्थः अवगतः विवक्षापि अवगता समुद्रः तीरस्य समीपे अत्यन्तं चञ्चलः वर्तते किन्तु यथा मध्यभागं गच्छामः तदानीं प्रशान्तः वर्तते कल्लोल उपसर्गः कल्लोल प्रयुक्तः विघ्नः तत्र कोऽपि नास्ति इति आशयः तद्यथा उपवेलं जलधिः अतिबहल चपल कल्लोलमाला परस्पर आस्फालन समुल्लसत् फेन पुञ्जस्तबकतया विकृतः मध्ये तु प्रशान्त सकल कल्लोलोपसर्गः मध्ये समुद्रः मध्ये कीदृशः वर्तते प्रशान्त सकल कल्लोल उपसर्गः उपसर्गः विघ्नः कल्लोलस्य यः उपसर्गः सकल कल्लोलस्य यः उपसर्गः सः इदानीं प्रशान्तो वर्तते अतः समुद्रस्य मध्यभागः कीदृशः स्वस्थः स्थिरतया अविकृतः तर्हि इदानीम् एक एव समुद्रः किञ्चित् देशावच्छेदेन विकृतः किञ्चित् देशावच्छेदेन अविकृतः किन्तु पौतिकः किं करोति अन्यस्मात् अन्यं देशं प्राप्नोति अन्यत् अन्येन प्राप्तुं शक्यते तस्य इदम् उदाहरणं पौतिकः पोतेन प्राप्नोति अस्तु तद्वत् जीवः प्राप्नोतु इत्युक्ते न जीवस्तु अत्यन्त अभिन्नः खलु ब्रह्मणा सह कोऽपि भेदो नास्ति अन्यत् अन्येन प्राप्तुं शक्यते जीवः कथं ब्रह्म प्राप्नुयात् इति आशयः पश्यन्तु जीवस्तु ब्रह्मैव इति किं केन प्राप्यताम् भेदाश्रयत्वात् प्राप्तेः प्राप्तिः इति किञ्चित् निरूपणीयं चेत् तत्र भेदः ययोः प्राप्तिः यः यं प्राप्नोति तयोः परस्परं भेदः अपेक्षितः अन्यथा प्राप्तिः निरूपयितुं न शक्यते भेदाश्रयत्वात् प्राप्तेः अस्तु इदानीं प्रौढिवादः कृत्वा चिन्तया किञ्चित् उच्यते किमित्युक्ते वस्तुतः जीवब्रह्मणोः भेदो नास्ति अतः किं केन प्राप्यतां जीवः ब्रह्म प्राप्नोति इति नैव व्यवहर्तुं शक्यते इति वस्तुस्थितिः किञ्चित् कालं सपोज इमेजिन् कुर्मः जीवब्रह्मणोः भेदः अस्तु नाम तथापि ब्रह्मणः प्राप्यकर्मता नास्ति इति उच्यते कथम् इत्युक्ते ब्रह्मणः विभुत्वं वर्तते खलु तर्हि सः तद् नित्यप्राप्तं वर्तते जीवेन किं ब्रह्म न प्राप्तं वा तादृशं किमपि स्थलं वर्तते वा यत्र ब्रह्म नास्ति ब्रह्मणः आनन्त्यम् उपपादनीयं चेत् त्रिविध परिच्छेद शून्यत्वं वक्तव्यं किल देशतोऽपि परिच्छेदो नास्ति कालतः परिच्छेदो नास्ति वस्तु परिच्छेदो नास्ति इति उच्यते खलु तर्हि देश परिच्छेदो नास्ति इत्यस्य कोऽर्थः तस्य अत्यन्ताभावः क्वापि नास्ति ब्रह्म अत्यन्ताभावस्य प्रतियोगी नैव भवति अत्यन्ताभाव अप्रतियोगित्वं ब्रह्मणि वर्तते इत्युक्ते सरलया भाषया ब्रह्म सर्वत्र वर्तते तर्हि यद्यपि ब्रह्मापेक्षया जीवः भिन्नः भवतु नाम किञ्चित् चिन्तयामः तथापि ब्रह्मणः प्राप्यत्वं तु नास्ति नित्यप्राप्तत्वात् विभुत्वेन नित्यप्राप्तत्वात् इति ग्रन्थकाराः वदन्ति पश्यन्तु अथ जीवः ब्रह्मणः भिन्नः तथापि न तेन ब्रह्म आप्यते कुतः ब्रह्मणो विभुत्वेन नित्यप्राप्तत्वात् इत्याह भाष्यकारः स्वरूपव्यतिरिक्तत्वे अपि ब्रह्मणः न आप्यत्वं
सर्वगतत्वेन नित्याप्तस्वरूपत्वात् सर्वेण ब्रह्मणः आकाशस्य इव मया आकाशः प्राप्तुं शक्यते वा न कुतः आकाशः सर्वगतः किल सः प्राप्तः एव वर्तते किं मया पुनः प्रयत्नेन सः प्राप्तव्यः नैव वक्तुं शक्यते अतः भाष्यकारैः आकाशः दृष्टान्तीकृतः वर्तते तर्हि इदानीम् आप्यत्वमपि नास्ति ब्रह्मणः इति आगतं संस्कार्यत्वं नास्ति सॉरी निर्वर्त्यत्वं नास्ति आप्यत्वं नास्ति विकार्यत्वं नास्ति इति एतावता निरूपितम् इतः परं संस्कार्यः मोक्षः ब्रह्मणि संस्कार्यत्वमस्ति इति पक्षम् अपि खण्डयन्ति अत्यन्तं समीचीनानि उदाहरणानि अत्र सन्ति संस्कार्यकर्मतामपाकरोति नापि संस्कार्यः इति पश्यन्तु मूले किं लिखितं नापि संस्कार्यो मोक्षः येन व्यापारमपेक्षेत संस्कारो हि नाम संस्कार्यस्य गुणाधानेन वा स्यात् दोषापनयनेन वा इति सरलाः भाष्यपङ्क्तयः सन्ति तासामेव अर्थं स्फुटीकर्तुम् उदाहरणादिकं प्रदर्शयन्ति भामतीकाराः पश्यन्तु संस्कार्य कर्मतामपाकरोति नापि संस्कार्यः इति द्वयी हि संस्कार्यता गुणाधानेन वा एकम् उदाहरणं दत्त्वा अग्रे दोषापनयनेन वा इति वदिष्यन्ति इदानीं गुणाधानेन संस्कार्यः कश्चित् इत्यत्र किञ्चित् उदाहरणं वक्तव्यं खलु तदर्थम् एकम् उदाहरणं वदन्ति वैज्ञानिकम् उदाहरणमिदं यथा बीजपूरकुसुमस्य लाक्षारसावसेकः तेन हि तत्कुसुमं संस्कृतं लाक्षासवर्णं फलं प्रसूते पश्यन्तु बीजपूरकुसुमम् इत्यनेन बीजपूर इत्यनेन कार्पासः विवक्षितः अस्ति तत्र वैज्ञानिकी प्रक्रिया का आदौ पुष्पम् उत्पद्यते तदेव फलरूपेण परिणमते इति स्थितिः तत्र बीजपूरकुसुमं किञ्चित् स्वीक्रियताम् तत्र लाक्षारसेन अभिषेकः कर्तव्यः लाक्षारसः तत्र स्थापनीयो वर्तते तेन किं भवति कुसुमं संस्कृतं भवति तेन संस्कृतेन कुसुमेन किं क्रियते इत्युक्ते तत् सवर्णं फलम् उत्पाद्यते यदि लाक्षारसावसेकः संस्कारः न तत्र कुसुमे क्रियेत तर्हि यथा भवन्तः जानन्ति शुभ्रवर्णीयं कार्पासफलम् अथवा कार्पासः अस्माभिः प्राप्तुं शक्येत किन्तु यदि लाक्षारसस्य यादृशो वर्णः तादृशवर्णवन्तं फलं वर्णवत् फलम् अस्माकम् अपेक्षितमस्ति तर्हि किं क्रियताम् इत्युक्ते कुसुमे तत्र संस्कारः कर्तव्यः वर्तते तदेव वदन्ति यथा बीजपूरकुसुमस्य लाक्षारसावसेकः तेन हि तत्कुसुमं संस्कृतं सत् किं करोति तत्कुसुमं संस्कृतं लाक्षासवर्णं फलं प्रसूते तर्हि गुणाधानेन संस्कारो भवति इत्यस्य इदम् उदाहरणम् अस्तु दोषापनयनेनापि संस्कारो भवति इत्यत्र किम् उदाहरणं प्रसिद्धमेव उदाहरणं पश्यामः दोषापनयनेन वा यथा मलिनम् आदर्शतलं निघृष्टम् इष्टकाचूर्णेन उद्भासितभास्वरत्वं संस्कृतं भवति आदर्शतलं वर्तते तत्र किञ्चित् मलं वर्तते तस्य मलस्य अपवारणं कर्तव्यं तदर्थम् इष्टकानां चूर्णं क्रियते तच्चूर्णम् उपयुज्य तस्य उपरि घर्षणं क्रियते तेन किं भवति दोषः अपगच्छति इदं पुनः पूर्वतनं रूपं प्राप्नोति उद्भासितभास्वरत्वं तत्र पुनरपि जायते वस्तुतः पुनः जायते इति न वक्तव्यं तद् मलवशात् आच्छादितमासीत् पुनः अभिव्यज्यते तर्हि दोषापनेनापि संस्कारो भवति इत्यस्य इदम् उदाहरणम् अस्ति पश्यन्तु कुत्र गतं दोषापनयनेन वा यथा मलिनम् आदर्शतलं निघृष्टम् इष्टकाचूर्णेन आदर्शतलं निघृष्टं वर्तते तेन किं भवति उद्भासितभास्वरत्वं संस्कृतं भवति इत्युक्ते दोषः अपगतः इति कृत्वा संस्कृतं भवति तर्हि इदानीम् अस्माभिः इदं ज्ञातं संस्कारः कर्तव्यः चेत् गुणस्य आधानं वा कर्तव्यं दोषस्य अपनयः वा कर्तव्यः तर्हि ब्रह्मणः संस्कार्यत्वं वर्तते इति यो मन्यते तेन किं वक्तव्यं ब्रह्मणि गुणाधानं वा अस्ति इति वक्तव्यं दोषापनयः वा ततः कर्तुं शक्यते इति वक्तव्यं किन्तु इदं वक्तुं न शक्यते इति स्थितिः किमर्थम् इति पश्यामः
तत्र न तावत् ब्रह्मणि गुणाधानं संभवति, ब्रह्मणि गुणाधानं न संभवति इति प्रतिज्ञा। किमर्थं न संभवति इत्युक्ते तत्र विकल्पाः क्रियन्ते भामतीकारैः। यः गुणः ब्रह्मणि आधीयते, पश्यन्तु, ब्रह्मणः संस्कारः कर्तव्यः, तदर्थं किं क्रियतां, गुणाधानेन ब्रह्म संस्कृतं भवतु। तर्हि ब्रह्मणि कश्चित् गुणः आधेयो वर्तते, तत्र भामतीकारैः विकल्पः क्रियते, यः गुणः आधीयते ब्रह्मणि इति त्वया उच्यते, सः गुणः ब्रह्मणः स्वभावो वा ब्रह्मणः सकाशात् भिन्नः वा इति विकल्पः क्रियते। यदि सः ब्रह्मणः स्वभावः एव, तर्हि सः कथम् आधेयः? स्वभावः तु नित्यः वर्तते खलु, सः पूर्वं नासीत् इदानीम् आधेयः, आधातुं प्रयत्नेन आधातुं शक्यते वा? न शक्यते। यदि ब्रह्मणि यो गुणः विवक्षितः सः ब्रह्मणः स्वभाव एव, तर्हि तस्य आधेयत्वं नास्ति, स्वभावस्य नित्यत्वात् इति स्थितिः। यदि तु सः ब्रह्मणः अत्यन्तं भिन्नः, तदानीमपि कश्चित् क्लेशः, टेक्निकल क्लेशः अस्ति इति भामतीकाराः वदन्ति। पश्यन्तु, गुणो हि ब्रह्मणः स्वभावो वा भिन्नो वा, स्वभावश्चेत् कथम् आधेयः? तस्य नित्यत्वात्। स्वभावः नित्यः किल, नित्यश्चेदेव सः स्वभावः इति उच्यते। गच्छति आगच्छति गच्छति आगच्छति चेत् सः स्वभावः न, विकारः इति उच्यते। स्वभावश्चेत् कथम् आधेयः? तस्य नित्यत्वात्। अस्तु, भिन्नः अस्तु, तर्हि कश्चित् गुणः ब्रह्मणः सकाशात् भिन्नः गुणः ब्रह्मणि आधीयते इति स्वीक्रियतां। तदानीं कः दोषः? भिन्नत्वे तु कार्यत्वेन मोक्षस्य अनित्यत्वप्रसङ्गः। इत्युक्ते इदानीं ब्रह्मणि कश्चन गुणः आनीतः, पूर्वं सः नासीत्, तर्हि इदानीं किं जातम्? अनित्यत्वम् आयाति, उत्पाद्यत्वेन अनित्यत्वम् आयाति, कृतकत्वेन अनित्यत्वम् आयाति मोक्षस्य इति स्थितिः। भिन्नत्वे तु कार्यत्वेन मोक्षस्य अनित्यत्वप्रसङ्गः। किञ्च अन्योपि एकः टेक्निकल दोषः वर्तते, न च भेदे धर्मधर्मी भावः। ययोः अत्यन्तभेदः वर्तते, तयोः धर्मधर्मी भावः नास्ति। अयम् अस्य धर्मः इति कदा वक्तुं शक्यते? तयोस्तादात्म्यम् अस्ति चेत्। पश्यन्तु, कदाचित् अयम् अंशः अवगन्तुं न शक्येत, यतोहि एतस्मिन् विषये विचारः यः आसीत् कटकहाटकभामत्याम् आसीत्, सः भागः अस्माभिः परित्यक्तः वर्तते। अतः पङ्क्तिद्वयस्य अर्थः कदाचित् न अवगम्येत। तथापि अहं सरलया भाषया इदं वक्तुम् इच्छामि, अत्यन्तभिन्नयोः धर्मधर्मी भावो नास्ति। यत्र धर्मधर्मी भावः अस्ति तत्र अवश्यं तादात्म्यं तयोः सम्बन्धः, न तु अत्यन्तभेदः। तादात्म्यं नाम भेदोऽप्यस्ति अभेदोऽप्यस्ति इति आशयः। तदेव वदन्ति, न च भेदे धर्मधर्मी भावः। गवाश्ववत्, गौः अश्वः इति अनयोः अत्यन्तभेदः वर्तते, तयोः कदापि धर्मधर्मी भावो न भवति। गवि अश्वो वा न भवितुम् अर्हति, अश्वे गौः न भवितुम् अर्हति। अत्यन्तभेदे सति धर्मधर्मी भावो नास्ति। अस्तु, अत्यन्त अभेदे सति अस्ति वा? तथापि नास्ति इति वदन्ति। भेदाभेदश्च व्युदस्तः विरोधात्। द्वयोरपि आत्यन्तिकं एकत्र न भवितुम् अर्हति इत्यपि तत्र कटकहाटकभामत्यां निरूपितं वर्तते। भेदोऽप्यस्ति, आत्यन्तिकः भेदोऽप्यस्ति, आत्यन्तिकः अभेदोऽपि अस्ति इति नैव वक्तुं शक्यते, विरोधः किल भवति इति आशयः। तर्हि तादात्म्यमस्ति इत्युक्ते तत्र कुत्रचित् अभेदः पारमार्थिकः, भेदः काल्पनिकः, कुत्रचित् भेदः काल्पनिकः कुत्रचित् भेदः पारमार्थिकः, अभेदः काल्पनिकः इति तत्र व्यवस्थापितम् अस्ति। तं भागं वयम् अनन्तरं पश्यामः। इदानीं तु एतावदेव ज्ञातव्यम्, अत्यन्तं भेदः अस्ति चेत् धर्मधर्मी भावो न भवति, किञ्च भेदाभेदः व्युदस्तः वर्तते। एतत् स्मरन्तु। तदनेन अभिसन्धिना उक्तम्, अनेन तात्पर्येण भगवत्पादैः उक्तम्, अनाधेयातिशय ब्रह्मस्वरूपत्वान्मोक्षस्य। गुणाधानेन ब्रह्मणः संस्कारः न कर्तुं शक्यते। कुतः? विकल्प्य दूषणं तत्र यत् कृतं तदस्माभिः स्मर्तव्यम्। अस्तु, गुणाधानेन ब्रह्मणः तत्र संस्कार्यत्वं मास्तु, दोषापनयनेन भवतु नाम इत्युक्ते तदपि निराकरोति।
द्वितीयं पक्षम् आक्षिपति, सॉरी, द्वितीयं पक्षम् अपक्षिपति, परिहरति इति आशयः। नापि दोषापनयनेन, पश्यन्तु, दोषाः यदि सन्ति तर्हि कयाचित् क्रियया दोषस्य अपनयनं कर्तुं शक्यते। दर्पणे मालिन्यम् अस्ति चेत् इष्टकाचूर्ण निघर्षणेन तद् अपसारयितुं शक्यते। इदानीं ब्रह्मणि दोषाः नैव सन्ति यस्य निवृत्तिः स्यात्। दोषाः स्युः चेत् खलु तस्य निवृत्तिः। निवृत्त्यर्थं प्रथमतः प्रतियोगी अपेक्षितः, नास्त्येव प्रतियोगी। ब्रह्मणि दोषाः नैव सन्ति, निर्दुष्टं ब्रह्म, कथं तस्य दोषापनयनेन संस्कार्यत्वं स्यात् इति आशयः। अशुद्धिः सती दर्पणे निवर्तते। दर्पणे अशुद्धिः वर्तते इति कृत्वा निवर्तते, न तु ब्रह्मणि असती निवर्तनीया। ब्रह्मणि कापि अशुद्धिः नास्त्येव। अशुद्धिः यदि अभविष्यत् तर्हि तस्य निवृत्तिः अपि अभविष्यत्, तस्याः निवृत्तिरपि अभविष्यत्, किन्तु नास्त्येव खलु ब्रह्मणि अशुद्धिः। कथं निवर्तनीया? नित्यनिवृत्तत्वात्। नित्यं निर्दुष्टं ब्रह्म, कदापि तत्र दोष संस्पर्शः नास्ति इति। एतदुपरि एका शङ्का शङ्कते, स्वात्मधर्मः एव। पश्यन्तु, मोक्षः नाम ब्रह्मस्वभावः एव, किन्तु अविद्यया आवृतः। अविद्या इति मलस्थानीयः कश्चित् पदार्थः, तेन अविद्यारूपमलेन आवृतम् अस्ति ब्रह्म संसारावस्थायां। तस्याः अविद्यायाः मलरूपायाः अपाकरणार्थं काचित् क्रिया अपेक्षिता, तर्हि सः दोषः वर्तते खलु ब्रह्मणि। अविद्यारूप मालिन्यं ब्रह्मणि वर्तते, दोषो नास्ति इति कथं त्वया वक्तुं शक्यते? तादृशस्य दोषस्य वारणार्थम् उपासनादिकम् अनुष्ठेयं, ब्रह्मणः संस्कारः कर्तव्यः इति आशयेन अग्रिमम् आक्षेपं करोति पूर्वपक्षी। शङ्कते स्वात्मधर्म एव इति। पश्यन्तु, मूले पंक्तिः कथमस्ति? स्वात्मधर्मः एव सन् तिरोभूतः मोक्षः क्रियया आत्मनि संस्क्रियमाणे अभिव्यज्यते। क्रिया किं करोति? आच्छादितं मोक्षम् अभिव्यनक्ति। क्रियया मोक्षः अभिव्यज्यते, तदर्थम् आत्मनः संस्कारः अपेक्षितः। स्वात्मधर्मः एव मोक्षः, किन्तु संसारावस्थायां तिरोहितः। तस्य तिरोधानम् अपनेतव्यं। तस्य प्रकाशो यथा स्यात् तथा कर्तव्यं। किं क्रियतां? क्रियया आत्मनः संस्कारः क्रियताम्। तदानीं तिरोभूतः, पूर्वं तिरोभूतः मोक्षः अधुना अभिव्यज्यते इति वक्तुं शक्यते खलु इति पूर्वपक्षिणामाशयः। पश्यामः, ब्रह्मस्वभावः एव मोक्षः, अनादि अविद्यामलावृतः, उपासनादि क्रियया आत्मनि संस्क्रियमाणे अभिव्यज्यते। तत्र अभिव्यजते इति मुद्रितम् अस्ति, अभिव्यज्यते इति तत्र मुद्रणदोषः अस्माभिः परिहर्तव्यः। न तु क्रियते। मोक्षः क्रियते, मोक्षः उत्पद्यते, मोक्षः जायते चेत् खलु अनित्यत्वं स्यात्। इदानीं मोक्षः ब्रह्मणः स्वभावः एव, किन्तु इदानीं तिरोभूतः वर्तते। तत्र मालिन्यम् अपसारितं चेत् सः पुनरपि अभिव्यज्यते, न तु उत्पद्यते किन्तु अभिव्यज्यते। किं मालिन्यं वर्तते? अविद्यारूपं मालिन्यं वर्तते। अस्तु, मालिन्यमलस्य वारणं कथं क्रियतां? क्रियया, उपासनरूपया क्रियया आत्मनः संस्कारः क्रियताम्। आत्मनि यो दोषः अविद्यारूपः वर्तते सः अपसार्यतां, तदानीं मोक्षः अभिव्यज्यते इति वक्तुं शक्यते किल इति आशयः पूर्वपक्षिणां। ब्रह्मस्वभाव एव मोक्षः, अनाद्यविद्यामलावृतः, उपासनादिक्रियया आत्मनि संस्क्रियमाणे अभिव्यज्यते। न तु क्रियते। मोक्षः न क्रियते किन्तु अभिव्यज्यते। एतदुक्तं भवति। पश्यन्तु, तात्पर्यं किमस्ति? नित्यशुद्धत्वम् आत्मनः असिद्धम्। क्षणात् प्राक् सिद्धान्तिना उक्तमासीत् ब्रह्मणि मालिन्यं नास्त्येव खलु, दोषाः सन्ति चेत् खलु ते अपसारयितुं शक्यन्ते। दोषाः एव न सन्ति, नित्यशुद्धं ब्रह्म, तर्हि कथं दोषापनयनेन तस्य संस्कारः इति सिद्धान्तिना पृष्टमासीत्। इदानीं पूर्वपक्षी किं वदति? नित्यशुद्धत्वं ब्रह्मणः नास्ति, तन्न स्वीकर्तव्यं त्वया। अविद्यामालिन्यं तत्र वर्तते, तस्य मालिन्यस्य वारणार्थम् उपासना अनुष्ठेया।
तेन दोषापनयनं भवति ततश्च मोक्षः अभिव्यज्यते न तु क्रियते इति कथयितुः पूर्वपक्षस्य आशयः कः अस्ति? एतदुक्तं भवति नित्यशुद्धत्वम् आत्मनः असिद्धम्। आत्मनः नित्यशुद्धत्वं न सिद्धं। किमर्थं? तत्र अशुद्धिः वर्तते। का अशुद्धिः वर्तते उच्यते? संसारावस्थायाम् अविद्यामलिनत्वात् इति पूर्वपक्षः। शङ्कामिमाम् अपाकरोति, शङ्कां निराकरोति न। कुतः? क्रियाश्रयत्वानुपपत्तेः इति। पश्यन्तु, वस्तुतः अत्र भामतीकाराणां प्रस्थाने यत् मतं वर्तते तस्य मूलम् इदम्। अज्ञानं किमाश्रितम् इति एका चर्चा वेदांत प्रपंचे, वेदांत शास्त्र प्रपंचे चलति। विवरणादि आचार्यैः किम् उक्तमस्ति? शुद्ध ब्रह्माश्रिता एव अविद्या इति उक्तमस्ति। किन्तु भामतीकाराः इदं नाङ्गीकुर्वन्ति। अविद्या शुद्ध ब्रह्मणि वर्तते चेत् शुद्धत्वम् एव न स्यात् ब्रह्मणः। अतः ते किं वदन्ति? जीवाश्रिता वर्तते अविद्या, जीवे वर्तते, ब्रह्म विषयिणी अविद्या जीवाश्रिता इति यत् प्रसिद्धं मतं। विवरण भामत्योः भेद निरूपणावसरे इदमेव मतं प्राधान्येन निरूपयन्ति। विवरणाचार्याणां मते अविद्या जीवा ब्रह्माश्रिता, भामतीकाराणां मते तु अविद्या जीवाश्रिता इति भेदं वदन्ति। तस्य भामतीकाराणां मतम् अत्र स्पष्टं भवति। पश्यन्तु, न अविद्या ब्रह्माश्रया किन्तु जीवे इति अस्ति। ब्रह्माश्रया इत्यस्य ब्रह्माश्रिता इत्यर्थः। कथमयमर्थः? समासः सम्यक् कर्तव्यः। ब्रह्म आश्रयः यस्याः अविद्यायाः सा अविद्या ब्रह्माश्रया। कोऽर्थः? ब्रह्माश्रिता इत्यर्थः। तर्हि अविद्या ब्रह्माश्रया वा न इति वदन्ति भामतीकाराः। किन्तु जीवे, जीवाश्रिता सा अविद्या, सा तु अनिर्वचनीया इत्युक्तं। तर्हि किं? तेन प्रकृते किम् आयातं? तेन नित्यशुद्धमेव ब्रह्म। तर्हि नित्यशुद्धे ब्रह्मणि कथं दोषापनयनं कर्तुं शक्यते? दोषाः न सन्ति खलु। अभ्युपेत्य तु अशुद्धिं क्रियासंस्कार्यत्वं दूष्यते। भोः, भाष्यकारैः इदं दूषणं न उक्तं। भाष्यकारैः किं कृतं? प्रौढिवादेन उत्तरं दत्तम्। अस्तु नाम नित्ये शुद्धे ब्रह्मणि कश्चित् दोषः, तथापि ब्रह्मणः दोषापनयनेन तत्र संस्कार्यत्वं न उपपादयितुं शक्यते इति आशयः वर्तते। अभ्युपेत्य तु अशुद्धिं क्रियासंस्कार्यत्वं दूष्यते। कया पंक्त्या? क्रियाश्रयत्वानुपपत्तेः आत्मनः आत्मनि क्रिया नैव उपपद्यते इति आशयः वर्तते। इदम् इतोपि उपपादनीयमस्ति, किन्तु कश्चित् समयः अपेक्षितः स्यात्। अतः अद्य इहैव समापयामि। यदि प्रश्नाः सन्ति तर्हि अवश्यं पृच्छन्तु। प्रायः भावयामि अद्य विचारः अत्यन्तं सरलः आसीत्, क्लेशाः न्यूनाः स्युः। अवशिष्टं भागं श्वः पश्यामः। प्रश्नाः सन्ति चेत् अवश्यं पृच्छन्तु। आचार्यः नमो नमः। नमस्ते। तत्र अज्ञानं ब्रह्मणः विषयः जीवशास्त्रयः कदाचित् एवं भवति, तत् कथम् इति एकवारं किञ्चित् बोधयन्तु। एवम् आचार्याः भवद्भिः यत् वाक्यम् उक्तं खलु, तत्र कश्चित् दोषः आसीत्। अज्ञानं ब्रह्मणः विषयः इति न, ब्रह्म अज्ञानस्य विषयः इति। अज्ञानेन किं विषयीक्रियते? ब्रह्म विषयीक्रियते। ब्रह्म विषयकम् अज्ञानम्। अत्र मतभेदो नास्ति। विवरणाचार्यैः अपि तदेव उच्यते, ब्रह्म विषयकम् अज्ञानम्। भामतीकारैः अपि तदेव उच्यते, ब्रह्म विषयकम् अज्ञानम्। किन्तु इदम् अज्ञानं कुत्र तिष्ठति, किमाश्रितं भवति इत्यत्रैव मतभेदः वर्तते। ब्रह्म, शुद्ध ब्रह्म एव अज्ञानस्य आश्रयः इति विवरणाचार्यैः उच्यते। जीवः, जीवे एव अज्ञानं वर्तते, अज्ञानं जीवाश्रितम् इति भामतीकारैः उच्यते। अज्ञानस्य आश्रयः कः, विषयः कः इति प्रश्नः। अज्ञानस्य विषयः शुद्धं ब्रह्म उभयोः मते, किन्तु अज्ञानस्य आश्रयः कः इत्यत्र मतभेदः वर्तते। अज्ञानस्य आश्रयः ब्रह्मैव इति विवरणाचार्याः, अज्ञानं ब्रह्माश्रितं न किन्तु जीवाश्रितम् इति भामतीकाराणाम् अभिप्रायः।
तर्हि ब्रह्मणः विषयः न भवति, अज्ञानस्य विषयः भवति। न ब्रह्मणः विषयः इति न, अज्ञानस्य विषयः ब्रह्म। अज्ञानं किं विषयीकरोति? पश्यन्तु, घटेन्द्रियसन्निकर्षे जाते सति घटज्ञानं जायते। इदं घटज्ञानं किम् इत्युक्ते घटविषयकं ज्ञानं। ज्ञानेन किं विषयीकृतं? घटः विषयीकृतः। एवमेव घटं न जानामि इति यदा अहं व्यवहरामि तदानीं ज्ञानं तु अज्ञानविषयकम्। अज्ञानेन किं विषयीकृतं? घटं न जानाति खलु, तर्हि अज्ञानस्य विषयः घटः। तर्हि इदं मम विवक्षितम्। अज्ञानस्य कः विषयः? ब्रह्मणः कः विषयः इति नास्ति प्रश्नः, अज्ञानस्य कः विषयः? ब्रह्म विषयः, उभयोः अपि मते। इत्युक्ते ब्रह्मविषयकम् अज्ञानं वर्तते इति। तत् कुत्र वर्तते? ब्रह्मणि वर्तते वा जीवे वर्तते वा इत्यत्र मतभेदः। अस्तु, धन्यवादः सर। धन्यवादः। आचार्यः, पूर्वं बौद्ध विषये यदुक्तं तत्र उत्तरत्र विशुद्धविज्ञान धारा भविष्यति, तदेव मोक्षः इति ते वदन्ति इति उक्तं। तत्र मम प्रश्नः एवमस्ति, विशुद्ध विज्ञानस्य क्षणिकविज्ञानस्य धारा इति चेत् तस्य धारायाः अधिकरणं किञ्चित् अपेक्षितं। तत्र मनः अन्तःकरणम् अधिकरणम् अपेक्षितं। तादृश मनः तत्र मोक्षावस्थायाम् अवस्थितं भवति इति ते अभ्युपगच्छन्ति वा इति मम प्रश्नः। यतोहि अस्मन् मते तु सूक्ष्मशरीरं स्थूलशरीरं सर्वम् अवगच्छति, मोक्षावस्थायां तत् सर्वं नास्ति इत्येव। किन्तु तेषां मते यदा क्षणिकविज्ञानं तत्र अपेक्षते, विशुद्धक्षणिकविज्ञानधारा, तस्य धारायाः अधिकरणं किञ्चित् अपेक्षितं। तादृश मनः ते अभ्युपगच्छन्ति वा इति मोक्षावस्थायाम् इति प्रश्नः। एवं प्रश्नः समीचीनः अस्ति, किन्तु अस्य उत्तरम् इदमित्थम् इति अहमपि न जानामि। इदं तु चिन्त्यमस्ति, बौद्धैः मोक्षावस्थायां मन आदि पदार्थाः अङ्गीक्रियन्ते न वा इति तु ज्ञातव्यमस्ति। तदर्थं तदीयः प्रकरणग्रन्थः पठनीयो भवेत् कदाचित्। अस्तु, प्रश्नः समीचीनः अस्ति, मया प्रश्नः अवगतः, सम्यक् प्रश्नः अस्ति। विज्ञानधारा, विशुद्धविज्ञानधारा, तस्याः आश्रयः कश्चिदस्ति न वा? सम्यक् अस्ति, मयापि ज्ञातव्यमस्ति। आचार्यः, तत् यदि पञ्चपादिका विवरणदृशा ब्रह्म आश्रितं यदि भवति अज्ञानं, तत् कथं तर्हि तस्य समाधानं भवति? समाधानं कस्य समाधानम् आचार्यः? नाम ब्रह्मणि अज्ञानं कथम् आश्रितरूपेण तिष्ठति इति। ब्रह्मणि, शुद्धे ब्रह्मणि अज्ञानं। पश्यन्तु, इदानीं ब्रह्मविषयकम् अज्ञानं ब्रह्माश्रितमेव भवति, स्वरूपसम्बन्धेन तत्र वर्तते इति। नाम तत्र क्लेशः कोऽपि नास्ति खलु। क्लेशः कः? ब्रह्माश्रितम् अज्ञानं चेत् क्लेशः कः अस्ति? ब्रह्मणि अज्ञानं कथं तिष्ठति इत्यर्थः। हाँ, अस्य एकम् अत्यन्तं समीचीनम् उत्तरमस्ति आचार्याः, परिभाषादिषु आगतमस्ति। किं न पश्यसि संसारं तत्रैव अज्ञानकल्पितम् इति। ब्रह्मणि अज्ञानं कथं वर्तते इति अस्माभिः प्रश्नः क्रियते, किन्तु समग्रं जगदेव तत्र वर्तते चेत् एकम् अज्ञानं तत्र वर्तते इति स्वीकर्तुं कः क्लेशः अस्माकम्? अक्षमा भवतः केयं साधकत्वप्रकल्पने किं न पश्यसि संसारं तत्रैव अज्ञानकल्पितम् इति प्रायः वार्तिककाराणां वचनं वर्तते। यस्मिन् ब्रह्मणि समग्रं जगदेव मया कल्पितं वर्तते, तत्र किञ्चित् जगत्कारणत्वम् इति एकः धर्मः कल्प्यते चेत् कापि हानिः नास्ति किल। एवमेव अज्ञानं तत्र वर्तते इत्युक्ते कापि हानिः नास्ति इति आशयः। किन्तु इयं विवरणरीतिः। धन्यवादः। तदपि अज्ञानम् अध्यस्तम् इत्येव स्वीकृत्य एवम् उक्तम्। सम्यक् सम्यक्। स्वसमानसत्ताकधर्मरहितत्वम् अपेक्षितम्। ब्रह्मणि कतिवा धर्माः कल्प्यन्ताम्, ते सर्वेपि व्यावहारिकाः इति स्वीक्रियते चेत्, व्यावहारिकाः धर्माः ब्रह्मणि स्वीक्रियन्ते चेत् कापि हानिः नास्ति, अद्वैतहानिर्नास्ति इत्येव। द्वितीयः पक्षः यः स्वीकृतः विकार्यः इति, तस्य तेषां के ते इति उक्तं वा कुत्रापि तत्र कुत्रापि? प्रथमः तु बौद्धः इति, द्वितीयः ये उच्यन्ते तत्र ते
ते के एवं टीकायां तु न उल्लिखितम् अस्ति, किन्तु वेदान्ति एकदेशिनः एव स्युः इमे अवश्यम्। वेदावेदवादिनः स्यात् इति नाम प्रपञ्च इति कश्चित् वर्तते खलु, ते वृत्तिकाराः। अनिर्वाच्या विद्या द्वितय सचिवस्य प्रभवतो विवर्ता यस्यैते वियदनिलतेजो भवनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतम्।